Bhagavad Gita, Chapter 6, Text 26. Yato, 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 nischalati, nischalati, yato, yato, nischalati, yato, yato, nischalati, yato, yato, nischalati, manas, manas, chanchalam, chanchalam, manas, chanchalam, मनश्चञ्चलम् अस्थिरम् अस्थिरम् मनश्चञ्चलमस्थिरम् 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 यतो यतो निश्चलति मनश्चञ्चलमस्थिरम् यतो यतो निश्चलति मनश्चञ्चलमस्थिरम् यतो यतो निश्चलति मनश्चञ्चलमस्थिरम् ततस् ततस् ततो ततो ततस्ततो ततस्ततो नियम नियम यैतद् ऐतद् नियमैतद् नियमैतद् ततस्ततो नियमैतद् ततस्ततो नियमैतद् ततस्ततो नियमैतद् आत्मनि आत्मनि एव एव आत्मन्येव आत्मन्येव वशं वशं आत्मन्येव वशं आत्मन्येव वशं नयेत् नयेत् आत्मन्येव वशं नयेत् आत्मन्येव वशं नयेत् आत्मन्येव वशं नयेत् ततस्ततो नियमैतद् आत्मन्येव वशं नयेत् ततस्ततो नियमैतद् आत्मन्येव वशं नयेत् ततस्ततो नियमैतद् आत्मन्येव वशं नयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरम् ततस्ततो नियमैतद् आत्मन्येव वशं नयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरम् ततस्ततो नियमैतद् आत्मन्येव वशं नयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरम् ततस्ततो नियमैतद् आत्मन्येव वशं नयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरम् ततस्ततो नियमैतद् आत्मन्येव वशं नयेत्।